हे स्वामिनादकरुणाकरदीनबन्धो श्रीपार्वतीशमुखपङ्कज पद्मबन्धो श्रीशादिदेवगणपूजितपादपद्मा वल्लीसुनादनमदेहि करावलम्बं देवादिदेवसुतदेवगणादिनाथ देवेन्द्रवन्द्यमृदुपङ्कज मञ्जुपादा सुगीत कीर्ते। वल्ली सनाद मम देहि करावलम्बम् नित्यान्नधाननिरता किलरोगहारन् तस्मात् प्रधानपरिपिमुरितभक्तकामा वल्ली सनाद मम देहि करावलम्बम् क्रौञ्चासुरेन्द्रपरिकण्डनशक्तिशूला पाशादिशस्त्रपरमण्डितदिव्यपानी श्रीकुण्डलेषु श्रुततुण्डशिखीन्द्रवाहा वल्लीसनादमम देहि खरावलम्बं देवादिदेवरथमण्डलमद्य वीत्या देवेन्द्रपीठनगरं दृढचापहस्तम् शूरं निहत्य सुरकोटिपिरीट्यमाना वल्ली सनाद मम देहि करावलम्बम् हारादिरत्नमनियुक्तकिरीटहारा केयूरकुण्डलसकवचाभिराम हे वीरतारकजयामरबृन्दवन्द्या वल्लीसनाद मम देहि करावलम्बम् पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोहै पञ्चामृतैः प्रमुदितेन्द्रमुखै मुनीन्द्रैः पट्टाभिषिषितहर्युक्तपरासनाथा वल्लीसनादमम देहि करावलम्बम् श्रीकार्तिकेयकरुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुश्चचित्तम् भुक्वा तु मावकलादरकान्ति कान्त्या वल्लीसनाथमम देहि करावलम्भुम् सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमयान्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्याष्टकमिदं प्रातवृद्धाय पठेत् कोटिजन्मकृतं पापं तच्छणा देव नश्यति